नमोस्तु ते महादेवी कल्याणि शाम्भवी वेद विनुते जगदम्ब नमोऽस्तु ते जगतामाधिभूता त्वं जगत्त्वं जगदाश्रया एकाप्यनेकरूपासि जगदम्ब नमोऽस्तु ते सृष्टिस्थितिविनाशानां हेतुभूतेमुदिस्तु ते प्रसीददेव विनुते जगदम्बनमोऽस्तु ते सर्वेश्वरी नमस्तुभ्यं सर्वसौभाग्यदायिनी सर्वशक्तियुते नन्ते जगदम्ब नमोऽस्तु ते विविधारिष्टशमनि त्रिविधोत्पातनाशिनि प्रसीददेवि ललिते जगदम्बनमोऽस्तु ते प्रसीदकरुणा सिन्धो त्वत्तः कारुणिकापरा यतो नास्ति महादेवी जगदम्बनमोऽस्तु ते शत्रुं जय जयं देहि सर्वान् कामाश्च देहि मे भयं नाशयरोगांश्च जगदम्बनमोऽस्तु ते जगदम्बनमोऽस्तु ते हि ते जय शम्भोर्दयिते महामते कुलदेवी नमोऽस्तु ते सदा हृदिमे तिष्ठयतोऽसि सर्वदा तुलजापुरवासिन्या देव्यः स्तोत्रमिदं परं यः पठेत् प्रयतो सर्वान् कामान् स आप्नुयात् इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीवासुदेवानन्दसरस्वतीविरचितं श्री देव्याः स्तोत्रं सम्पूर्णम्